नमस्कारः। ईपीजी पाठशालायां भवतां समेषां पुनरेकवारं स्वागतम्। अहमस्मि श्यामदेवमिश्रः। अहं राष्ट्रीयसंस्कृतसंस्थाने मुक्तस्वाध्यायपीठे ज्योतिषशास्त्रे वरिष्ठसहायकाचार्यः अस्मि। मित्राणि, सम्प्रति भवन्तः पञ्चमम् अध्यायं होराशास्त्रस्य पठिष्यन्ति। इतः प्राक् गते चतुर्थे अध्याये भवन्तः आधानाध्यायमाश्रित्य तत्सम्बन्धि विषयान् पठितवन्तः। आधानाध्याये विशिष्य गर्भधारणकालः, गर्भधारणक्षमाक्षमत्वं, गर्भसम्भवासम्भवत्वं, गर्भस्थशिशोः सम्बन्धिनः शुभाशुभत्वं, तन्मातृपित्रोः शुभाशुभत्वम् इत्यादि बहुविधविषयान् भवन्तः पठितवन्तः। सम्प्रति अस्मिन् पञ्चमे अध्याये ये मुख्यविषयाः सन्ति तेषु अन्यतमः भवति ग्रहाणां स्थानवस्त्रादिज्ञानं, ग्रहाणां स्थानादिबलविचारः, ग्रहाणां मित्रशत्रोः विचारश्च। तर्हि अस्य पाठस्य ये पाठ्यविषयाः सम्पूर्णतया ये सन्ति तान् पश्यामः एकवारं। तत्र आदौ प्रस्तावना, पुनः ग्रहाणां स्थानवस्त्रादिगुणधर्मज्ञानं, ग्रहाणां द्रव्यं, ग्रहाणां ऋत्वादिज्ञानं, ग्रहाणां दृष्टिस्थानं, तयोः कालरसयोः ग्रहकारकत्वं, ग्रहाणां कालरसादिज्ञानचक्रं, मित्रामित्रचक्रम् इति एते विषयाः भवद्भिः अध्येष्यन्ते अस्मिन् पाठे। प्रेयांसच्छात्राः ग्रहाधीनं जगत्सर्वम् इति प्रथितमस्ति खलु। तस्य कोऽभिप्रायः? वस्तुतः स्थावरजङ्गमात्मकेऽस्मिन् निखिले जगति यत्किमपि वस्तु वर्तते तत् सर्वं ग्रहैः प्रभावितं। किमपि स्थानं भवतु, किमपि वस्तु वा, किमपि द्रव्यं भवतु, कोऽपि रसः वा, सर्वमपि ग्रहैः प्रभावितमेव। उदाहरणार्थं वह्नेः कारकः सूर्यः भवति, तथा जलस्य कारकः चन्द्रः। न केवलं जलस्य कारकः चन्द्रः, प्रत्युत जलं यत्र यत्र विद्यते खलु तस्तत् स्थलस्यापि कारकः असौ चन्द्र एव। यथा स्नानागारस्य, जलाशयस्य, वापीकूपतडागादीनां समेषां जलीयस्थानानां कारकः कः? अयं चन्द्र एव। तथैव रसविषये पश्यामः। रसाः भवन्तः जानन्त्येव षड् भवन्ति: कटु, लवण, तिक्त, मिश्रित, मधुर, अम्ल, कषाय। एतेषां षड् रसादीनां कारकः अपि एते सूर्यादिग्रहाः एव। यथा सूर्यः कटुरसस्य कारकः, चन्द्रः लवणरसस्य कारकः इति एवं क्रमेण। तर्हि यदि समेषां द्रव्याणाम् अथ च जलस्य रसानां कारकाः एते ग्रहाः यदि भविष्यन्ति तर्हि तस्य कथनस्य कः अभिप्रायः? तेन वस्तुतः यदि ग्रहाः पीडिताः स्युः, ग्रहः यदि निर्बलः स्यात्, यथा कथञ्चित् सः पीडितो भवेत्, तत्सम्बन्धि विषयाः अपि तथैव दुष्प्रभाविताः भविष्यन्ति। नाम यदि चन्द्रः निर्बलः अस्ति, पीडितः अस्ति चेत् जलमपि दूषितं, दुष्प्रभावितं वा भवेत्। तथैव कस्यचिदपि ग्रहविशेषस्य पीडिते सति तत्सम्बन्धि वस्तु अपि दुष्प्रभावितं भविष्यति। अतः एव सूर्यचन्द्रग्रहणयोः किं क्रियते? पाकस्य, भोजनस्य निषेधः अस्ति। यतोहि सूर्यग्रहणे सूर्यः अथ च चन्द्रग्रहणे चन्द्रः दुष्प्रभावितः भवति। तेन तज्जन्यकराणां दुष्प्रभावितत्वात् तत्सम्बन्धिवस्तूनां, स्थलानां, विषयाणां वा दुष्प्रभावितत्वं। तथैव अन्यदपि पश्यतु, सर्वेषां धातूनामपि कारकाः एते ग्रहाः एव। यथा ताम्रस्य सूर्यः, मणेः चन्द्रः, सुवर्णस्य मङ्गलः इति एवं क्रमेण धातूनामपि एते कारकाः। अतः कथनस्य अयमाशयः यत् जगति यत्किमपि वस्तु वर्तते तस्मिन् कस्यचित् ग्रहस्य प्रभावः वरीवर्ति। अतः तेषां वस्तूनां के के कारकाः ग्रहाः तद्विषये अस्मिन् पाठे भवन्तः पठिष्यन्ति। तदतिरिच्य ग्रहाणां बलविषयेपि भवन्तः अस्मिन् पाठे ज्ञानं लप्स्यन्ति। तर्हि आगच्छन्तु पठामस्तावत् पाठम्। ग्रहाणां स्थानवस्त्रादिके गुणधर्मः।
यथा प्रस्तावनायां मया उदीरितं यत् ग्रहाणां स्थानवस्त्रादिषु कारकत्वं भवत्येव, तर्हि कस्य ग्रहस्य कस्मिन् स्थले अथवा कस्य स्थलस्य कारकत्वं कस्य ग्रहस्य स्यात् अथवा भवति इति सम्प्रति पश्यामः। सूर्यादारभ्य शनिपर्यन्तं ग्रहाणां क्रमेण स्थानं भवति। यथा देवमन्दिरं, जलस्थानम्, अग्निस्थानं, क्रीडास्थानं, कोशस्थानं, शयनस्थानं, ऊसरभूमिस्थानम् इति। तत्र सूर्यस्य स्थानं भवति देवमन्दिरं। देवालयस्य कारकः कः? सूर्यः। जलस्थानम् अर्थात् न केवलं जलाशयः, प्रत्युत स्नानागारः भवतु, वापी भवतु, कूप भवतु, तडागः भवतु, नदी, सागरः इत्यस्य एतेषां कारकः कः? चन्द्रः। भौमस्य अग्निस्थानं। यदि अग्निस्थानम् उच्यते चेत् महानसस्य कारकः भौमः भवितुमर्हति। तदतिरिच्य यज्ञशालायाः अपि कारकः स एव भौमः। पुनः क्रीडास्थलस्य, विहारस्थलस्य, सम्प्रति उद्यानानि भवन्ति खलु, तत्र उद्यानस्य कारकः कः भविष्यति? अयं बुधः एव। पुनः गुरुः कोशागारस्य कारकः, वित्तकोशस्य। भवतः गृहेपि कुत्रचित् स्थलविशेषे धनादिकं स्थाप्यत एव, तर्हि तत् स्थलस्य यत्र सञ्चितधनस्य स्थानं वर्तते तस्य कारकः कः भविष्यति? अयं गुरुः। शुक्रः शयनस्थलस्य। तदतिरिच्य शनिः ऊसरभूमेः अथवा उत्करभूमेः, यत्र उत्कराणि भवन्ति, अवकराणि भवन्ति, तस्य कारकः कः भवति? अयं शनिः एव। एतावता स्थानविषये भवद्भिः ज्ञानं लब्धं। सम्प्रति स्थानमतिरिच्य कस्य वस्त्रस्य कः ग्रहः कारकः इति पश्यामः। तर्हि आदौ सूर्यः। सूर्यः स्थूलवस्त्रस्य कारकः भवति, द्योतकः भवति। चन्द्रः नूतनवस्त्रस्य। भौमः अग्निदग्धवस्त्रस्य, अग्निना दग्धं यद् वस्त्रं वर्तते तस्य कारकः कः? अयं मङ्गलः। बुधः तु जलेन आप्लावितस्य अथवा आर्द्रितस्य वस्त्रस्य, अवक्लिन्नस्य वस्त्रस्य कारकः कः भविष्यति? अयं बुधः। पुनः साधारणवस्त्रस्य कारकः गुरुः। नूतनं पुरातनं वा वस्त्रं स्यात्, बृहस्पतेः न नूतनं न च पुरातनम्, अर्थात् मध्यमवस्त्रं, तर्हि मध्यमवस्त्रस्य कारकः कः जातः? अयं गुरुः। पुनः दृढवस्त्रस्य कारकः शुक्रः। तथा जीर्णशीर्णं यद्वस्त्रम् अभवत् तस्य पुरातनस्य जीर्णशीर्णवस्त्रस्य कारकः शनिः। इत्थम् एतावता भवद्भिः स्थानस्य अथ च वस्त्रस्य कारकाः के ग्रहाः अस्मिन् विषये ज्ञानं लब्धम्। सम्प्रति प्रत्येकं ग्रहस्य किं द्रव्यम्, अर्थात् कस्य द्रव्यस्य कः ग्रहः कारकः इति पश्यामः। तत्र सूर्यस्य धातुः ताम्रं, चन्द्रस्य मणिः, भौमस्य धातुः सुवर्णः, बुधस्य कांस्यः, गुरोः रजतं। परन्तु यदा गुरुः स्वक्षेत्रे भवेत् तदा सुवर्णमपि तस्यैव गुरोः भवति, अर्थात् सुवर्णस्यापि कारकः गुरुः भवितुमर्हति। मुक्तायाः कः कारकः भवति? शुक्रः। पुनः कृष्णलौहस्य अयसः कारकः शनिरेव। इति एवं क्रमेण द्रव्याणां कारकत्वं निर्धारितं। ग्रहाणां ऋत्वादिज्ञानं। मित्राणि, लग्नद्रेष्काणगताधिकस्य बलिनः ग्रहस्य अनुसारेण ऋतुज्ञानं क्रियते। यथा लग्ने यदि शनिः स्यात् तर्हि शिशिर ऋतुः, तेन शिशिर ऋतोः कारकः कः अभवत्? शनिः। पुनः शुक्रः भवति वसन्त ऋतोः कारकः, तत्र कामस्य, मदनस्य, शयनकक्षस्य कारकः यतो हि शुक्रः, अतः वसन्त ऋतोः मधुमासस्य कारकः अपि अयं शुक्र एव भविष्यति। पुनः भौमः तु ग्रीष्म ऋतोः, यतो हि भौमस्तु किं वर्तते? तत्र दाहकता अस्ति खलु, महानसस्य अग्निस्थलस्य कारकः भवति, अतः घर्मोत्पादकस्य ग्रीष्म ऋतोः कारकः अपि अयं भौम एव भवितुमर्हति। पुनः चन्द्रः, सः तु जलस्य कारकः, अतः वर्ष ऋतोः कारकः कः भवति? चन्द्रः। पुनः शरद ऋतोः कारकः गुरुः। तथा चन्द्रः वर्ष ऋतोः कारकः। किमर्थं? यतो हि चन्द्रस्तु जलकारकः,
जलस्य अथवा जलाशयस्य अथवा जलस्थानं यत्र स्यात् तस्य कारकः अयं चन्द्रः एव भवति। तर्हि वर्षर्तोः अपि कारकः चन्द्रः यदि भवति चेत् तत्र नास्ति विप्रतिपत्तिः, नास्ति किमपि आश्चर्यं। पुनः बुधः शरदृतोः कारकः, तथा गुरुः हेमन्तर्तोः कारकः इति एवं क्रमेण ऋतूनां कारकाः एते ग्रहाः भवन्ति। अनया रीत्या एवं लग्ने यदि शनेः द्रेष्काणं भवेत् तदा शिशिरादि ऋतवः पूर्वोक्ताः भवन्ति। नाम द्रेष्काणवशात् लग्नद्रेष्काणे ग्रहस्य स्थितिवशात् ऋतोः ज्ञानं कर्तव्यं। वस्तुतः एतेषां प्रयोजनं व्यवहारे सूतिकायाः वस्त्रादि ज्ञानसमये भवति, अथ च अपहृतवस्तूनां ज्ञानाय अपि अस्य प्रयोजनं भवति। नष्टहृतवस्तुद्रव्यादिपदार्थस्य अपि ज्ञानं मिथः तादात्म्यं संस्थाप्य फलादेशकथने सारल्यं भवति। अतः एतेषां वस्तूनाम् एतेषां विषयाणामपि ज्ञानं भवद्भिः करणीयमेव। सम्प्रति तद्विषयकः यः श्लोकः वराहमिहिरेण उच्यते तत् पश्यतु। देवाम्बग्निविहारकोशशयनक्षित्युत्करेशाक्रमात् वस्त्रं स्थूलमभुक्तमग्निकहतं मध्यं दृढं स्फाटितं ताम्रं स्यान्मणिहेमयुक्तरजतान्यर्काच्च मुक्तायसी द्रेष्काणैः शिशिरादयः शशरुचग्यग्वादिषूद्यत्सु वा इति। देवाम्बग्निविहारकोशशयनक्षित्युत्करेशाः क्रमात्, क्रमात् अर्थात क्रमशः सूर्यादिग्रहादारभ्य पूर्वोक्तानि स्थलानि तत्तद्ग्रहस्य कारकत्वेन निर्धारितानि। नाम देवस्य अर्थात देवालयस्य, अम्बोः अर्थात जलाशयस्य, पुनः अग्निः अर्थात अग्निस्थलस्य, विहारस्य विहारस्थलस्य, कोशस्थलस्य, शयनस्य एवं उत्करस्य कारकाः सूर्यादयः ग्रहाः भवन्ति। पुनश्च वस्त्रं स्थूलमभुग्नमग्निकहतं, वस्त्रं कीदृशं वस्त्रं? स्थूलं वस्त्रं, स्थूलवस्त्रस्य कारकः सूर्यः। अभुक्तं नाम नवीनं वस्त्रं यस्य वस्त्रस्य उपभोगः एतावता न कृतः तदभुक्तं, तर्हि अभुक्तस्य कारकः चन्द्रः, अग्निहतस्य मङ्गलः, कहतस्य बुधः इति एवं क्रमेण वस्त्राणां कारकत्वं भवति। पुनः ताम्रं स्यान्मणिहेम, ताम्रस्य कारकः सूर्यः, मणेः कारकः चन्द्रः, हेम्नः कारकः मङ्गलः इति एवं क्रमेण धातूनामपि कः कः ग्रहः कारकः इति निर्धार्यते। तदनन्तरं लग्नद्रेष्काणमाश्रित्य शिशिरादि ऋतूनां कारकत्वं निर्धार्यते। श्लोके शशरुचग्यग्वादि इत्यनेन श अर्थात् शनिः, शु अर्थात् शुक्रः, रु अर्थात् रुधिरः, रुधिरस्य कारकः कः भवति? मङ्गलः भवति। अतः रु इत्यनेन मङ्गलस्य बोधः। पुनः चम् अथवा च इत्यस्य अर्थात् चन्द्रः, ज्ञ ज्ञ अर्थात् बुधः, एवं गु अर्थात् गुरुः, तथा आ अर्थात् आदित्यः इति एवं क्रमेण ग्रहाः ज्ञातव्याः। सम्प्रति ग्रहाणां दृष्टिस्थानं वराहमिहिरेण उच्यते। 13 त्रिकोणचतुरस्रसप्तमान्यवलोकयन्ति चरणाभिवृद्धितः इति। 13 अर्थात् तृतीयः भावः, दशमः भावः। पुनः त्रिकोण, त्रिकोण इत्यनेन कः भावः? पंचमः भावः, नवमः भावश्च। चतुरस्र, चतुरस्य इत्यनेन कः भावः? चतुरस्य इति कथनेन चतुर्थः भावः, अष्टमः भावश्च, पुनः सप्तमः भावः। तर्हि एतेषु भावेषु ग्रहाः अवलोकयन्ति, पश्यन्ति, कथं? चरणाभिवृद्धितः, एकैकचरणवृद्धिक्रमेण, अर्थात सर्वेपि ग्रहाः यत्र तिष्ठन्ति तस्मात् स्थानात् तृतीयं भावं तथा दशमं भावं एकचरणदृष्ट्या पश्यन्ति। पुनः यत्र तिष्ठन्ति तस्मात् पंचमं भावं तथा नवमं भावं अर्धदृष्ट्या पश्यन्ति। पुनः यत्र तिष्ठन्ति तस्मात् चतुर्थं भावं अथ च अष्टमं भावं त्रिपाददृष्ट्या पश्यन्ति। तथा सर्वेपि ग्रहाः यत्र भवन्ति तस्मात् सप्तमं भावं पूर्णदृष्ट्या पश्यन्ति इति तु एकः नियमः।
अपरः नियमः वर्तते, तदुच्यते रविजामरेज्य रुधिराः परे च ये क्रमशो भवन्ति किल वीक्षणेऽधिकाः। अर्थात रविजः, रविजः कः? शनिः, रवेः जातः रविजः, रवेः पुत्रः, तर्हि रवेः पुत्रः कः वर्तते? शनिः। पुनः अमरेज्यः, अमरेज्यः अर्थात कः? अमराः के? देवाः। तर्हि अमरैः देवैः ईज्यः पूजितः यः कः? देवैः पूजितः कः भवितुमर्हति? तेषां गुरुः, अतः बृहस्पतिः अथवा गुरुः अमरेज्य इति पदेन अवगम्यते। पुनः रुधिरः, रुधिरः पूर्वमेव भवद्भिः ज्ञातः मङ्गलः। तर्हि एते ये ग्रहाः सन्ति नु, शनिः, गुरुः, मङ्गलश्च, एते क्रमशः पूर्णदृष्ट्या त्रिदशभावं, त्रिकोणभावं, चतुरस्रभावं च पश्यन्ति। कथनस्य अयम् आशयः यत् शनिः सप्तमं भावमतिरिच्य तृतीयदशमभावयोः अपि तस्य पूर्णदृष्टिः भवति। तथैव गुरोः सप्तमे तु पूर्णदृष्टिः पतत्येव, परन्तु सप्तममतिरिच्य पञ्चमनवमभावयोरपि विशिष्टतया पूर्णदृष्टिः भवति। तथैव मङ्गलस्य सप्तमे तु पूर्णदृष्टिः भवति, परन्तु सप्तममतिरिच्य चतुर्थ अष्टमयोरपि पूर्णदृष्टिः भवति। अनेन ग्रहाः यत्र यत्र स्थिताः भवन्ति तस्मात् स्थानात् त्रिदशस्थानं पादमेकं, नवपञ्चमं स्थानं द्विपाददृष्ट्या, चतुर्थाष्टमस्थानं त्रिपाददृष्ट्या तथा सप्तमं स्थानं पूर्णदृष्ट्या पश्यन्ति। शनैश्चरस्तु तदतिरिच्य त्रिदशस्थानं बृहस्पतिः नवमपञ्चमं स्थानम् एवं भौमः चतुर्थाष्टमस्थानमपि पूर्णदृष्ट्या पश्यति। सम्प्रति ग्रहाणां कालरसयोः निर्देशः। प्रत्येकं कालखण्डस्य कश्चन स्वामी ग्रहः विद्यते। तर्हि कस्य कालखण्डस्य कः स्वामी इति जिज्ञासायाम् उच्यते सूर्यादिग्रहाः अयन, मुहूर्त, दिन, ऋतु, मास, पक्ष, वर्षाणां स्वामिनः भवन्ति। यथा सूर्यस्य कारकत्वं कुत्र? अयने, तेन सूर्येण अयनस्य ज्ञानं भवति। चन्द्रेण मुहूर्तस्य क्षणस्य वा, भौमेन दिनस्य, बुधः कस्य कारकः? ऋतोः। सामान्यतया तत्रापि षडर्तुषु प्रत्येकस्य ऋतोः कारकाः ग्रहाः अस्माभिः पूर्वं पठिताः, परन्तु सामान्यतया ऋतोः कारकः बुधः। पुनः बृहस्पतिः कस्य कारकः? मासस्य। तथा शुक्रः पक्षस्य एवं शनिः वर्षस्य। यतोहि शनिः सर्वाल्पगतिकः भवति, अत्यन्त अल्पवेगेन ग्रहेषु गच्छति, अतः सर्वाधिक एतस्य प्रयोजनं किम् इति पुनः मनसि जिज्ञासा भवति नु। तदुच्यते कि प्रश्नकाले लग्ने येषां ग्रहाणां नवमांशः भवेत् तत्तुल्यं व्यतीतकाले कार्यस्य सिद्धिः असिद्धिर्वा वक्तव्या। अर्थात नवमांशखण्डतुल्यसमये कार्यं भविष्यति इति वक्तुं शक्यते। अत्र सूर्यादिकालक्रमेण नवमांशखण्डादिसंख्यकक्रमेण नवमांशसंख्यकः अयनादि मुहूर्तादि वा समये कार्यस्य सिद्धिः वक्तव्या इति भावः। सम्प्रति भोजनादिपदार्थेषु रसः भवति, तर्हि तस्य प्रत्येकं रसस्य कः कारकः ग्रहः इति पश्यामः। मित्राणि, प्रकृतौ अनेके रसाः सन्ति। तत्र कः ग्रहः कस्य रसस्य कारकः अथवा कस्मिन् रसे कस्य ग्रहस्य प्राधान्यम् इति वराहमिहिरेण उच्यते यत् सूर्यः कटुरसस्य कारकः, चन्द्रः लवणस्य, भौमः तिक्तरसस्य कारकः निम्बादिकस्य, बुधः मिश्ररसस्य, जीवः मधुररसस्य, शुक्रः अम्लस्य एवं शनिः कषायरसस्य द्योतकः भवति। प्रयोजनमिदं यद् गर्भाधानसमये यः ग्रहः बली भवेत् तद्ग्रहानुसारं गर्भवती स्त्री भोजनं कर्तुम् इच्छति। एतस्य प्रयोगः व्यवहारे अन्यत्रापि कर्तुं शक्यते। पुनः कालरसादि ज्ञानाय भवन्तः चक्रं पश्यन्तु। अस्मिन् विषये बृहज्जातककालेन
किमुक्तम् इति पश्यन्तु तावत्। अयनक्षणवासरर्तवो मासोर्धं च समाश्च भास्करात् कटुकलवणतिक्तमिश्रिता मधुराम्लौ च कषाय इत्यपि। कटुलवणतिक्तमिश्रित मधुर अम्ल कषाय इति एतेषां क्रमशः रसानां कारकाः सूर्यादिग्रहाः इति। एतावता भवद्भिः रसद्रव्यादिषु ग्रहाणां कारकत्वं पठितम्। सम्प्रति सूर्यादिग्रहाणां मित्रामित्रत्वविचारः क्रियते। अयि भो मित्राणि, यथा मया पूर्वम् उक्तं, यथा मनुष्येषु मित्रता शत्रुता वा भवति नु, तथैव ग्रहेषु अपि भवति। तत्र वराहमिहिरेण उच्यते, जीवो जीवबुधौ सितेन्दुतनयौ व्यर्काविभौमक्रमात् द्वीन्दर्काविकुजेन्द्विनाश्च सुहृदः केषाञ्चिदेवं मतम्। सत्युक्ते सुहृदस्त्रिकोणभवनात् स्वात्स्वान्त्यधिधर्मपाः स्वोच्चायुस्सुखपास्वलक्षणविधेः नान्यैर्विरोधादिति। मित्राणि, श्लोकेऽस्मिन् वराहेण अन्येषां विदुषां मतम् उपस्थापितं। तत्र सः वदति यत् ग्रहाणां नैसर्गिकमित्रशत्रुविचारः केषाञ्चिन्मते एवं वर्तते। सूर्यस्य बृहस्पतिः मित्रं, गुरुसौम्यौ चन्द्रस्य, सौम्यः अर्थात् बुधः, तर्हि बुधः गुरुश्च चन्द्रस्य मित्रे। सितः अर्थात् शुक्रः, इन्दुतनयः अर्थात् बुधः, इन्दोः तनयः पुत्रः, इन्दोः अर्थात् चन्द्रस्य पुत्रः कः वर्तते? बुधः। अतः एव सौम्यः इति उच्यते, यतोहि सोमस्य इदं सौम्यं, सोमस्य अपत्यः पुमान् इति सौम्यः। तर्हि सौम्यः कः? बुधः। एतौ शुक्रबुधौ भौमस्य मित्रे। सूर्यवर्जिताः सर्वे एव बुधस्य मित्राणि, भौमरहिताः सर्वे एव बृहस्पतेः सुहृदः। विगतौ चन्द्रार्कौ येभ्यः ते सर्वे एव शुक्रस्य मित्रं। नाम रविचन्द्रौ हित्वा अन्ये सर्वेपि शुक्रस्य मित्राणि भवन्ति। भौमचन्द्रसूर्यः एते सौरस्य शत्रवः, अत एव व्यर्काः विभौमक्रमात् इति उक्तं। तर्हि भौमः, चन्द्रः, सूर्यः एते त्रयः शनेः मित्राणि न भवन्ति। तदतिरिच्य अन्ये शनेः मित्राणि भवन्ति। एवं तु केषाञ्चिन्मतं न बहुना। तदतिरिच्य लोकव्यवहारे यवनाचार्यस्य यद्मतं तदपि पश्यन्तु। पुनः अग्रे चलामः। सम्प्रति वराहस्य यः विचारः वर्तते ग्रहाणां शत्रुमित्रत्वविषयकः, तत् पश्यामः। वराहस्य मते रवेः शुक्रशनिश्च शत्रु, बुधः समः एवं अपरे ग्रहाः मित्राणि भवन्ति। एतत् ज्ञानार्थं चक्रं पश्यन्तु। सूर्यस्य मित्राणि कानि? चन्द्रः, मङ्गलः, गुरुः मित्राणि भवन्ति एतानि। पुनः बुधः समः भवति, तथा शनिशुक्रौ शत्रु। चन्द्रस्य सूर्यः बुधः एतौ द्वौ मित्रे स्तः। तथा भौमः, मङ्गलः, शुक्रः, शनिः ते अवशिष्टाः ग्रहाः तस्य समत्वेन भवन्ति, यतोहि चन्द्रस्य शत्रुः न भवति। पुनः मङ्गलस्य सूर्यः, चन्द्रः, गुरुः एते त्रयः मित्राणि। शुक्रः अस्य समः भवति, एवं अपरौ ग्रहौ अस्य शत्रु। एवं क्रमेण चक्रद्वारा सर्वेषां ग्रहाणां शत्रुमित्रसमत्वज्ञानं भवितुमर्हति। शत्रुमन्दसितौ समश्च शशिजो मित्राणि शेषा रवेः। रवेः शत्रुमन्दसितौ, मन्दः अर्थात् शनिः, सितः अर्थात् शुक्रः, एतौ द्वौ रवेः शत्रु। समः कः? शशिजः। शशिजः अर्थात् बुधः, असौ तु रवेः समः भवति। शेषाः नाम मङ्गलः, गुरुः, चन्द्रः एते रवेः मित्राणि भवन्ति। पुनः पश्यतु, तीक्ष्णांशुः हिमरश्मिजश्च सुहृदौ। तीक्ष्णांशुः, तीक्ष्णाः अंशवः यस्य सः तीक्ष्णांशुः कः? सूर्यः। पुनश्च हिमरश्मिजः, हिमवद् रश्मयः यस्य सः हिमरश्मिः अर्थात् चन्द्रः, तस्मात् जातः अर्थात् बुधः, चन्द्रस्य पुत्रः बुधः। तर्हि सूर्यः बुधश्च एतौ द्वौ सुहृदौ। कस्य? शीतगोः, शीताः गावः यस्य सः शीतगुः अर्थात् चन्द्रः, तस्य चन्द्रस्य।
अवशिष्टाः समाः भवन्ति कस्य अस्यैव चन्द्रस्य तेन चन्द्रस्य शत्रुः नास्तिको। पुनः जीवेन्दूष्णकराः कुजस्य सुहृदः, कुजस्य अर्थात मंगलस्य, मंगलस्य सुहृदः के जीवः अर्थात गुरुः, इंदुः अर्थात चंद्रः एवं उष्णकरः, उष्णाः कराः किरणाः यस्य सः उष्णकरः अर्थात सूर्यः। तर्हि एते त्रयः नाम सूर्यः चंद्रः गुरुः कुजस्य मंगलस्य मित्राणि। ज्ञः अर्थात बुधः, बुधः कुजस्य अरिः अर्थात शत्रुः भवति। एवं सितार्की समौ, सितः अर्थात शुक्रः एवं अर्की, अर्कस्य पुत्रः पुमान् अर्की। तर्हि अर्की कः? तर्हि एतौ द्वौ नाम शनि शुक्रौ समौ भवतः कस्य? मंगलस्य। मित्रे सूर्यसितौ बुधस्य हिमगुः शत्रुः समाश्चापरे। बुधस्य अर्थात बुधस्य मित्रे सूर्यसितौ, सूर्यः सितः अर्थात शुक्रः, एतौ द्वौ बुधस्य मित्रे। हिमगुः अर्थात चंद्रः शत्रुः भवति। एवं अपरे अवशिष्टाः नाम शनिः मंगलः एवं बुधः, शनिः मंगलः एवं गुरुः, एते त्रयः बुधस्य शत्रवः भवन्ति। सूरेः सौम्यसितावरी, सूरेः अर्थात गुरोः सौम्यसितावरी, सौम्यः अर्थात बुधः एवं सितौ अर्थात शुक्रः। तर्हि बुध शुक्रौ सूरेः बृहस्पतेः शत्रु। एवं रविसुतः अर्थात शनिः गुरोः मध्यः अर्थात समः भवति। एवं अन्यथा अपरे भवन्ति, अपरे अर्थात अवशिष्टाः अन्यथा नाम समाः भवन्ति। सौम्यार्की सुहृदौ समौ कुजगुरुः शुक्रस्य शेषावरी, शुक्रस्य शुक्रग्रहस्य सौम्यार्की बुधः एवं शनिः, एतौ द्वौ सुहृदौ भवतः। पुनश्च द्वौ समौ कः कः? कुजः एवं गुरुः। तथा शेषौ नाम सूर्यचंद्रौ तस्य शुक्रस्य शत्रु। एवमेव शुक्रज्ञौ सुहृदौ समः सुरगुरुः सौरस्य, सौरस्य अर्थात शनेः सुहृदौ द्वे मित्रे शुक्रः अथ च बुधः। पुनः समः भवति सुरगुरुः नाम गुरुः तस्य समः भवति। एवं अरयः अन्ये शत्रवः भवन्ति। एवं क्रमेण तु नैसर्गिकरूपेण प्रत्येकं ग्रहस्य मित्र समाः अभूवन्। तदतिरिच्य तात्कालिकरूपेण के ग्रहाः मित्राणि भवन्ति इति उच्यते। ये प्रोक्ताः सुहृदस्त्रिकोणभवनात् तेमी मया कीर्तिताः। तर्हि ये सुहृदः मित्राणि त्रिकोणभवनात् ते मया उक्ताः इति कथनस्य अयम् आशयः। पुनः अग्रे चलामः। अत्र राहुकेत्वोः मित्रादिविचारे आचार्याः स्थानं न दत्तवन्तः। यतोहि इमौ द्वौ छायाग्रहौ स्तः, अतः छायायाः दृष्टिः न भवति, तत्र तस्य तु तमः छायात्वमेव स्वीक्रियते। सम्प्रति ग्रहाणां बलादिविषये ज्ञानं कुर्मः। तत्र आदौ स्थानबलं। स्थानबलं नाम यः ग्रहः यस्मिन् राशौ अथवा यस्मिन् भावे तिष्ठति तत्र स्थित्वा तस्य कियत् बलम् अस्ति इति स्थानबलम् इति उच्यते। तत्र वराहमिहिरः वदति स्वच्च सुहृत् स्वत्रिकोणनवांशैः स्थानबलं स्वगृहोपगतैश्च। अर्थात स्वकीये उच्चे यदि कोऽपि ग्रहः भवति, स्वकीये मित्रस्य राशौ यदि भवति, स्वस्य त्रिकोणे अर्थात मूलत्रिकोणे यदि कोऽपि ग्रहः भवति, अथवा स्वकीये नवांशे तिष्ठति, अथवा स्वकीये राशौ यदि तिष्ठति चेत् सः ग्रहः स्थानबली भवति। तदतिरिच्य अवशिष्टेषु स्थानेषु यदि ग्रहाः तिष्ठन्ति चेत् तेषां स्थानबलं न्यूनायते, स्थानबलं तेषाम् अल्पं भवति। एवं क्रमेण अवगन्तव्यं। नाम यदि समस्य गृहे भवति चेत् तस्य इतोपि अल्पं स्थानबलं, ततः यदि शत्रुगृहे भवति चेत् स्थानबलं इतोपि अपक्षीयते। तदतिरिच्य स्थानबलमतिरिच्य ग्रहाणां दिग्बलम् अपि उच्यते। तत्र प्रत्येकं ग्रहः दिग्विशेषे बली भवति। तत्र वराहमिहिरः वदति दिक्षु बुधाङ्गिरसौ रविभौमौ सूर्यसुतः सितशीतकरौ च। पूर्वादिदिक्षु क्रमेण एते ग्रहाः बलिनः भवन्ति। तर्हि बुधः एवं अंगिरसः, अंगिरसः अर्थात गुरुः, एवं बुधः गुरुः एतौ द्वौ पूर्वदिशि बलिनौ भवतः। रविभौमौ दक्षिणदिशि, सूर्यसुतः अर्थात शनिः पश्चिमे, एवं सितशीतकरौ,
सितः अर्थात शुक्रः एवं शीतकरः अर्थात चन्द्रः एतौ द्वौ उत्तरदिशि बलिनौ भवतः। तदेव उच्यते यत् ये ग्रहाः स्वोच्चे स्वमित्रभवने स्वमूलत्रिकोणे स्वनवांशे स्वराशौ स्थिताः भवन्ति ते स्थानबलिनः भवन्ति। लग्नम् अर्थात् उदयः। तर्हि लग्नं पूर्वदिक् भवति, दक्षिणदिक् अर्थात् दशमभावः, पुनः पश्चिमदिक् अर्थात् सप्तमभावः एवं उत्तरदिक् अर्थात् चतुर्थभावः। तर्हि पूर्वस्यां ज्ञजीवौ बलिनौ भवतः। तेन यदि लग्ने बुधजीवौ तिष्ठतः तर्हि तयोः दिग्बलत्वं भवति। एवं दक्षिणस्याम् अर्थात् दशमभावे यदि रविः अथवा भौमः भवति तर्हि तयोरन्यतरस्य दिग्बलत्वं स्यात्। पुनः शनिः यदि सप्तमे स्यात् तर्हि दिग्बली भवति। एवं शशि शुक्रौ यदि चतुर्थे अर्थात उत्तरदिशि भवतः तर्हि तौ बलिनौ भवतः। एवं ये ग्रहाः यत्र बलिनो भवन्ति तस्मात् सप्तमस्थाने ते निर्बलाः भवन्ति। उभयोः मध्ये अनुपातेन बलं साधनीयम्। सम्प्रति बलेषु अन्यतमं चेष्टाबलं। तत्र सूर्यचन्द्रौ उत्तरायणे बलिनौ भवतः। परिशेषाः अवशिष्टाः ये ग्रहाः नाम भौम बुध शुक्र शनयः यदा वक्रगामिनः भवन्ति चेत् ते बलिनः भवन्ति। तथा समागमगाः नाम ये ग्रहाः चन्द्रेण युक्ताः भवन्ति तेपि बलिनः भवन्ति। चेष्टाबलं तेषामपि भवति। वस्तुतः चन्द्रेण सह संयोगः एव ग्रहाणां समागमः इति उच्यते। रविणा सह यदा संयोगं कुर्वन्ति ग्रहाः तथा ते अस्तङ्गताः भवन्ति। अतः रविणा सह यदि कोऽपि ग्रहः भवति चेत् तस्य चेष्टाबलम् अपचीयते वा। पंचताराग्रहाणां परस्परं युद्धमपि भवति। तत्र युद्धे ये उत्तरदिशि भवन्ति ते बलिनः भवन्ति। दिवाकरेणास्तमयः समागमः शीतरश्मिसहितानां कुसुतादीनां युद्धं निगद्यते न्ययुक्तानाम् इति आचार्य विष्णुचन्द्रस्य मतम्। अत्र विस्तीर्णरश्मयः बलिनो भवन्ति। विस्तीर्णरश्मयः अर्थात् यस्य ग्रहस्य रश्मयः विस्तीर्णाः भवन्ति अर्थात् सुपुष्टाः भवन्ति सः ग्रहयुद्धे बली भवति। संग्रामे उत्तरोत्तरसंस्थाः ग्रहाः बलिनः भवन्ति। यः उत्तरदिशि भवति तस्मात् उत्तरे इतोपि यदि कोऽपि ग्रहः भवति चेत् सः तदपेक्षया इतोपि बली भवति, चेष्टाबली भवति। अतः एव बृहज्जातके उच्यते उदगयने रविशीतमयूखौ वक्रसमागमगाः परिशेषाः विपुलकरा युधि चोत्तरसंस्थाश्चेष्टितवीर्ययुताः परिकल्प्याः। एते ग्रहाः एवं क्रमेण चेष्टितवीर्ययुताः चेष्टावीर्य अर्थात् बलेन युक्ताः भवन्ति इति। पुनः ग्रहाणां कालबलं। कः ग्रहः कस्मिन् काले बली भवति इति उच्यते। निशि शशिकुशसौराः सर्वदा द्योह्नि चान्ये। निशि अर्थात् रात्रौ शशिः चन्द्रः कुजः एवं शनिः एते ग्रहाः बलिनः भवन्ति। सर्वदा ज्ञः अर्थात् बुधः सर्वदा बली भवति। एवं अन्ये अवशिष्टाः अह्नि अर्थात् दिवायां बलिनः भवन्ति। अर्थात् सूर्यः गुरुः शुक्रः एते दिने बलिनः भवन्ति। पुनः उच्यते बहुलसितगतः स्युः क्रूरसौम्याः क्रमेण। बहुल अर्थात् कृष्णपक्षे क्रूरग्रहाः एवं सितः अर्थात् शीतपक्षे अर्थात् शुक्लपक्षे सौम्यग्रहाः बलिनः भवन्ति। द्व्ययन दिवस होरा मासपैः कालवीर्यं शरुबुगुषु च साद्याः वृद्धितो वीर्यवन्तः। तर्हि उच्यते यत् चन्द्रमङ्गलशनयः रात्रौ बलिनो भवन्ति। बुधः सर्वदा अर्थात् सर्वस्मिन् काले बली भवति। एवं सूर्यः बृहस्पतिः शुक्रः एते दिवायां बलिनः भवन्ति। कृष्णपक्षे पापग्रहाः अर्थात् क्षीणश्चन्द्रः सूर्यः शनिः भौमः एवं पापयुक्तः बुधः एते बलिनः भवन्ति। तथा सौम्यग्रहाः शुक्लपक्षे बलिनः भवन्ति। तदतिरिच्य यस्य वर्षस्य अधिपतिः यः ग्रहः भवति तस्मिन् वर्षे स एव बली भवति। यस्य दिवसस्य ये ग्रहाः अधिपतयः तस्मिन् दिने ते ग्रहाः बलिनः भवन्ति। येषां यः होरा भवेत् सः ग्रहः तस्यां होरायां बली। यः मासेशः सः तस्मिन् मासे बली भवति। इत्थम् एवं क्रमेण कालबलं निर्धारितम्। इदानीं नैसर्गिकबलं कथयति। किं वदति? शकुबुगुषु च साद्याः वृद्धितो वीर्यवन्तः। अर्थात् शनिः कुजः बु अर्थात् बुधः गु अर्थात् गुरुः
शु अर्थात शुक्रः, च अर्थात चंद्रः एवं आ अर्थात आदित्यः अर्थात सूर्यः, एते क्रमेण उत्तरोत्तरं नैसर्गिक रूपेण बलिनः भवन्ति। अर्थात सर्वाल्पबली शनिः, ततः अधिकबली भौमः, तस्मात् बली बुधः, ततः अधिकः बली बृहस्पतिः, तस्मात् शुक्रः, ततश्चंद्रः एवं तस्मात् सूर्यः, अर्थात सूर्यः सर्वाधिकः बली भवति। इदं नैसर्गिक बलं यदा ग्रहयोः मध्ये अथवा ग्रहाणां मध्ये बलसाम्यम् उपर्युक्तेषु बलेषु साम्यं स्यात् तदा नैसर्गिकबलमाश्रित्य तेषां बलाबलत्वं निर्धारणीयं। सम्प्रति विषयसङ्ग्रहः। मित्राणि, एतावता अस्मिन् पाठे भवद्भिः ग्रहाणां रस, द्रव्य, स्थान, वस्त्रादीनां विषये ज्ञानं लब्धम्। अर्थात कस्य वस्त्रस्य कः स्वामी, यथा सूर्यः स्थूलवस्त्रस्य स्वामी, चन्द्रः नूतनवस्त्रस्य स्वामी, एवमेव देवालयस्य स्वामी सूर्यः, जलाशयस्य स्वामी चन्द्रः, तथैव रसस्य कटुरसस्य स्वामी सूर्यः, लवणस्य स्वामी चन्द्रः इति एवं क्रमेण भवद्भिः ग्रहाणाम् आधिपत्यं कस्मिन् कस्मिन् वस्तुनि भवति, स्थावरे जङ्गमात्मके वा इति ज्ञानं लब्धम्। तदतिरिच्य कालखण्डस्य स्वामी कः ग्रहः इति इदमपि ज्ञानं भवता अधिगतं। तदतिरिच्य ग्रहाणां मित्रामित्रत्वमपि भवता ज्ञातं। कः ग्रहः कस्य मित्रं कस्य शत्रु भवति इति तात्कालिकरूपेण तथा नैसर्गिकरूपेण। नैसर्गिकरूपेण तु कः ग्रहः कस्य स्वामी, कस्य मित्रं, कस्य शत्रु इति निर्धारितं, परन्तु तात्कालिकरूपेण कदा निर्धार्यते? यः ग्रहः यत् तिष्ठति तस्मात् द्वितीय तृतीय चतुर्थ भावेषु यः स्यात् एवं दशम एकादश द्वादश भावेषु यः स्यात्, ते ग्रहाः तात्कालिकरूपेण मित्रत्वेन व्यवह्रियन्ते। एवं अवशिष्टेषु भावेषु ये भवन्ति ते तात्कालिकशत्रवः भवन्ति। पुनः तात्कालिकनैसर्गिकरूपेण सम्बन्धं सुपरीक्ष्य कः अधिशत्रुः, कः अधिमित्रं, कश्च शत्रुः, कश्च समः इति सर्वं प्रपञ्चं भवता ज्ञातं। तदतिरिच्य ग्रहाणां बलविषयेपि भवता ज्ञानं लब्धम्। अर्थात् कः ग्रहः कस्मिन् काले बली भवति, कस्यां दिशि बली भवति इति एतत् सर्वं पुनश्च नैसर्गिकबलविषयेपि भवता ज्ञानं लब्धं। मन्ये इत्थम् अस्य पाठस्य अध्ययनेन ग्रहसम्बन्धिनः सर्वेपि मूलभूतविषयाः भवद्भिः अधिगताः स्युः इति शं धन्यवादाः।